श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आता शिर्डी माझे पंढरपूर ही छोटी आरती होईल। आरतीनंतर दर्शन रांग सुरू होईल और शिरडी माझे पंढरपुर यह छोटी आरती होगी। आरती के बाद दर्शन कतार शुरू होगी। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरिः ॐ। सूर्यरश्मिर्हरिकेशः पुरस्तात् सविता ज्योतिरुदया अजस्रम् तस्य पूषा प्रसवेदाति विद्वांसं पश्यन् विश्वा भुवनानि गोपाः। ध्येयः सदा सवितृमण्डलमध्यवरदे नारायण सरसिजासन सन्निविष्टा हेयुरवाणमकरकुण्डलवाण किरीटे हरे हिरणमय वपुर्घृतशङ्खचक्रः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सकलोपचारार्थे सकल पूजा परिपूर्णार्थे गन्धाक्षत पुष्पाणि समर्पयामि। अदधूपाः अश्वस्वतवा वृष्णाः शकणाधूपयामि देवयजने पृथिव्याः मघायद्वा मघसद्वा शीर्ष्णे धूपमग्रापयामि। अथ दीपम् चन्द्रमा स्वन्धरा सुपर्णो धावते देवे रयिं विषाङ्गं बहुलं पुरुस्पृहग्नो हरिर्दिक्कानिक्रददाय दीपं दर्शयामि। सद्गुरु साईनाथ देवताभ्यो नमः। अथ नैवेद्यार्थे उपहार नैवेद्यं निवेदयामि। चतुरस्त्रमण्डलं कृतवा तदुपरि नैवेद्यपात्रं निधाय गायत्री मन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुदराम् अमृतकृत्य ग्रासमुद्रया ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। मदीयपानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्धनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। सकलोपचारार्थे चरणकमले प्रार्थना पूर्वक नमस्कारं करोमि। अथ मंगल आराध्य दीपं दर्शयामि। शिरडी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर शुद्ध भक्ते चंद्र भागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा याहो याहो अवघ जन करो बाबा से वंदन साईं से वंदन करो बाबा से वंदन गणो म्हणे बाबा साये धाव पाव माझे आये पाव माझे आये धाव पाव माझे आये। श्री सच्चिदानंद सद्गुरु। साईनाथ महाराज के जय।